मित्रों नमः संस्कृताय। मैं शिव मिश्र केंद्रीय संस्कृत विश्वविद्यालय लक्ष्मणपुर परिसर से शास्त्री शिव मिश्र यूट्यूब समूह में आप लोगों का हार्दिक स्वागत अभिनंदन करता हूं। मित्र, आज मैं अर्थ संग्रह के 100 प्रश्नों को लेकर के उपस्थित हुआ हूं, जो कि ये अरुण सर के सानिध्य में ये वीडियो PDF हमको प्राप्त हुआ है। तो आप लोगों को तक मैं पहुँचाना चाहता हूँ। उन्होंने अनअकैडमी में इसको पढ़ाया है, तो उनके सानिध्य में ये वीडियो ये PDF हमको प्राप्त हुआ है, सभी को प्राप्त हुआ है। तो आप लोग ये PDF भी प्राप्त कर सकते हैं और वीडियो के माध्यम से सुन भी सकते हैं। अर्थसंग्रहस्य प्रणेता लोगाक्षी भास्करः अथातो धर्म जिज्ञासा कस्य दर्शनस्यामिदं सूत्रम पूर्वमीमांसायाः। कहें अथातो धर्म जिज्ञासा किस दर्शन का यह सूत्र है, तो कहें पूर्व मीमांसा का यह सूत्र है। मीमांसा दर्शनानुसारं वेदः कीदृशः भवति अपौरुषेयः। पूर्व मीमांसा दर्शनस्य सूत्रकारः वर्तते जैमिनिः। विधि निषेध सिद्धान्तस्य प्रतिपादकः दर्शनं वर्तते मीमांसायाः। पूर्वमीमांसा दर्शने कति अध्यायाः सन्ति? 12 अध्यायाः। अथातो धर्म जिज्ञासा इत्यस्मिन् सूत्रे अतः पदस्यार्थो भवति वेदाध्ययनस्य दृष्टार्थता। पूर्वमीमांसा मते वेदभागः कतिविधः वर्तते? 5 विधः वर्तते। विनियोग विधेः सहकारी प्रमाणानि भवन्ति 6। अर्थसंग्रहे कति विधा भावना स्वीकृता 2। विनियोक्त्रे श्रुतेः कति भेदाः सन्ति? 3। अज्ञातार्थज्ञापको वेदविभागः अस्ति। अर्थसंग्रहानुसारं विधि वर्तते। प्रयोजनवदर्थ विधानेन अर्थवान् भवति। अर्थसंग्रह अनुसारं विधि भवति। अर्थवादस्य कति भेदाः सन्ति? अर्थसंग्रहे 3 भेदाः भवन्ति अर्थसंग्रहे। अर्थसंग्रहानुसारं भावना प्रसंगे शाब्दी भावना कत्यस्मिन् अपेक्षते? कति अंशम् अपेक्षते? अंशत्रयम् अपेक्षते। पुरुष प्रवृत्त्या अनुकूल भावक व्यापार विशेष रूपा भावना वर्तते अर्थसंग्रहानुसारं शाब्दी भावना। एक बार हम पुनः पुरुष प्रवृत्ति अनुकूल भावक व्यापार विशेष रूपा भावना वर्तते अर्थसंग्रहानुसारं शाब्दी भावना वर्तते। मीमांसा दर्शनस्योपरि सर्वप्राचीन व्याख्या वर्तते शाबरभाष्यम्। अर्थसंग्रहानुसारं धर्मस्य लक्षणं चिनुतु। वेद प्रतिपाद्यः प्रयोजनवदर्थो धर्मः। वेद प्रतिपाद्यः प्रयोजनवदर्थो धर्मः इत्यस्मिन् धर्मलक्षणे वेद प्रतिपाद्यस्य ग्रहणं किमर्थं? भोजनादावतिव्याप्ति वारणार्थम्। अर्थसंग्रहानुसारं वैदिकवाक्ये व्यापार विशेषः किं निष्ठा भवति? लिंगादिशब्दनिष्ठः भवति। अर्थसंग्रहानुसारं विधिः कतिविधः? 4 विधः। लोगाक्षी भास्करः कृतिः वर्तते। प्रथमं कृतिः वर्तते अर्थसंग्रह। तृतीयं वर्तते तर्ककौमुदी। अंगप्रधान संबंधबोधको भवति विधि कथ्यते अर्थसंग्रहानुसारम्। अर्थात अंगप्रधान संबंधबोधको विधि कथ्यते अर्थसंग्रहानुसारं। विनियोग विधिः प्रयोग विधेः लक्षणं चिनुतु। अर्थसंग्रहानुसारं प्रयोग प्राशुभावबोधको विधिः। कर्मस्वरूप मात्रबोधको विधि कथ्यते अर्थसंग्रहानुसारम्। उत्पत्ति विधिः विनियोग विधेः सहकारी भूतानि 6 प्रमाणानि सोमेलयतु। श्रुतिलिंग वाक्य प्रकरण स्थान समाख्यारूपाणि। विनियोक्त्री श्रुतिः नास्ति अर्थसंग्रहानुसारम् अनेकपदरूपा। विनियोक्त्र श्रुतिः नास्ति अर्थसंग्रहानुसारं किम् अस्ति? अनेकपदरूपा नास्ति। यस्य शब्दस्य श्रवणाद् एव सम्बन्धः प्रतीयते सा कथ्यते अर्थसंग्रहानुसारं विनियोक्तृश्रुतिः। ब्रीहीणि प्रोक्षति कस्य श्रुतेः उदाहरणं वर्तते अर्थसंग्रह अनुसारं विभक्तिरूपायाः। यत्र समग्रांगोपदेशः
सा कथ्यते अर्थसंग्रहानुसारं प्रकृतिः द्रव्यादि अनुद्दिश्य केवलं विधीयमानं कर्म सा कथ्यते अर्थसंग्रहानुसारम् आराध उपकारकम् पदार्थबोधकवाक्यानां यः क्रमः सः भवति अर्थसंग्रहानुसारं पाठक्रमः भवितुर्भावनानुकूलो भावयितुर्व्यापारविशेषः सा कथ्यते अर्थसंग्रहानुसारं भावना प्रयोजन इच्छाजनितक्रिया व्यापारविशेषः सा कथ्यते अर्थसंग्रहानुसारम् आरथी भावना कथ्यते अग्निहोत्रं जुहोति कस्य उदाहरणं नास्ति अर्थसंग्रह दिशा विनियोगविधेः गुणविधेः यजेत स्वर्गकामः कस्योदाहरणं नास्ति अर्थसंग्रह दिशा प्रथमा चतुर्था नियमविधेः विशिष्टविधेः अर्थात यजेत स्वर्गकामः इन दो का उदाहरण नहीं है किसका नियम विधि का और विशिष्ट विधि का तंत्रवार्तिक इति ग्रंथस्य प्रणेता वर्तते कुमारिलभट्टः आदित्योयुपः कस्योदाहरणम् अर्थसंग्रहानुसारं गुणवादस्य परिसंख्याविधेः उदाहरणं चिनुतु अर्थसंग्रहानुसारं पंचनखा भक्ष्याः उभयोश्चतुयुग पदप्राप्तौ इतरव्यावृत्ति परो विधि कथ्यते अर्थसंग्रहानुसारं परिसंख्याविधि प्रमाणान्तरेण अप्राप्तस्य प्रापको विधिः कथ्यते अर्थसंग्रहानुसारम् अपूर्वविधिः सोमेन यजेत कस्य विधेः उदाहरणं वर्तते विशिष्टविधेः दधना जुहोति कस्योदाहरणं भवति अर्थसंग्रहानुसारं गुणविधेः भवति विनियोगविधेः भवति अर्थात द्वितीय चतुर्थ विधेः दधना जुहोति उदाहरणं भवति विभ्रम विवेक इति ग्रंथस्य प्रणेता मंडनमिश्रः वर्तते चित्रया यजेत पशुकामः इत्यत्र चित्रा शब्दस्य कर्मनामधेयत्वं किमर्थं वाक्यभेदभयात् सयेने नाभिचरण्य चरण्यजेत इत्यत्र सयेन शब्दस्य कर्मनामधेयत्वं किमर्थम् अर्थात शयेने नाभिचरण्ययजेत चरण्यजेत इत्यत्र शेन शब्दस्य कर्मनामधेयत्वं किमर्थं तद्वद् उपदेशात् तद्वद्यपदेशात् अर्थात तद्वदुपदेशात् इति कथ्यते परमाणान्तरेण विरोधे सति अर्थवादः भवति मीमांसानुसारं गुणवादः परमाणान्तरावगतार्थ बोधको अर्थवादः भवति मीमांसानुसारम् अनुवादः अग्निर्हिमस्य भेषजं कस्योदाहरणं भवति अर्थसंग्रहानुसारम् अनुवादस्य इंद्रो वित्राय व्रजमुदयक्षयत कस्योदाहरणं भवति अर्थसंग्रहानुसारं भूतार्थवादस्य अर्थसंग्रहस्य आंग्ल अनुवादकारः वर्तते डी.वी. गोखले परिसंख्याविधेः दोषेषु न परिगणितं वाक्यभेदः परिसंख्यायाः मुख्यप्रयोजनं वर्तते निषेधः विनियोगविधेः चरमं प्रमाणं वर्तते समाख्या भावना केन लकारेण ज्ञायते अर्थसंग्रहानुसारं सर्वैः लिट्लकारेण वा ज्ञायते लट्लकारेण ज्ञायते लिङ्गलकारेण ज्ञायते अर्थात् सर्वैः ज्ञायते भावना तत्र चान्यत्र च प्राप्तौ अस्यां कारिकायां कस्य लक्षणं वर्तते परिसंख्याविधेः लक्षणं वर्तते भावनायाः अंशत्रये साध्यस्य स्वरूपं किं भवति किं भावयेत इति भावनायाः अंशत्रये इति कर्तव्यतायाः स्वरूपं भवति कथं भावयेत निधेशस्य लक्षणं वर्तते अर्थसंग्रहानुसारं पुरुषस्य निवर्तकं वाक्यं व्रीहीन प्रोक्षति इत्यत्र प्रोक्षणविधेः अंगम अस्ति द्वितीया श्रुत्या शाब्दी भावनायाः साध्यं किं भवति अर्थसंग्रहानुसारम् आर्थी भावना वैश्यदेवेन यजेत इत्यत्र अग्निहोत्र शब्दस्य नामधेयत्वोपादको भवति तत प्रख्यशास्त्रं भवति अंगांगी भावबोधको विधि वर्तते विनियोग विधिः
परयोगशमवेतार्थस्मारकाः भवन्ति। अर्थसङ्ग्रहानुसारं मन्त्राः वैश्यदेवीं कृत्वा प्रजापत्यैः चरन्ति। कस्योदाहरणं वर्तते? अर्थसङ्ग्रहानुसारं प्रवृत्तिक्रमस्य इन्द्राग्नमेकादश दशकपालं निर्वपेत। कस्योदाहरणं वर्तते? अर्थसङ्ग्रहानुसारं पाठशाद्यस्य यवागुं पचति। कस्य लक्षणं वर्तते? अर्थसङ्ग्रहानुसारं अर्थलक्षणस्य वर्तते। पाठसादृश्यं कतिविधं भवति? अर्थसङ्ग्रहानुसारं द्विविधं भवति। यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति। कस्योदाहरणं भवति? अर्थसङ्ग्रहानुसारं वाक्यस्य उदाहरणं भवति। वह्रे देवसदनं दामीति। कस्योदाहरणं वर्तते? अर्थसङ्ग्रहानुसारं लिङ्गस्य। दर्शपूर्णमासाभ्यां स्वर्गं भावयेद। कस्योदाहरणं भवति? अर्थसङ्ग्रहानुसारं प्रकरणस्य। वितति विशेषः पौर्वापरेयरूपो भवति। क्रमः अर्थसङ्ग्रहानुसारं क्रमः। वेदं कृत्वा वेदीं करोति। कस्य श्रुतेः उदाहरणं वर्तते? अर्थसङ्ग्रहानुसारं केवलक्रमपरकस्य। वषट्कर्तुः प्रथमं भक्ष्य। कस्य श्रुतेः उदाहरणं वर्तते? अर्थसङ्ग्रहानुसारं क्रमविशिष्टपदार्थस्य। ज्योतिष्ठोम यागे कति पशुयागाः भवन्ति? इम्पोर्टेण्ट् क्वेश्चन् वर्तते त्रयः। त्रिषु पशुयागेषु न परिगणति। अर्थः संग्रह अर्थसङ्ग्रहदिशा। त्रिषु पशुयागेषु न परिगणित अर्थसङ्ग्रहदिशा। तनूनुपात। अत्र ह्ये वापन्ति। कस्योदाहरणं भवति? अर्थसङ्ग्रहानुसारं श्रौतिपरिसङ्ख्यायाः। यजितिषु ये यजामहं करोति नानुयाजेषु निषेधप्रसङ्गे। कस्योदाहरणं भवति? अर्थसङ्ग्रहानुसारं विकल्पप्रसक्तेः पर्युदासस्य उदाहरणं भवति। स्वाध्यायोऽधेतभ्यः अयं मन्त्रांशः अर्थसङ्ग्रहे कस्मिन् वेदविभागे आयाति? अर्थवादस्य। वायव्यं श्वेतमालभेत भूतिकामः। कस्योदाहरणं भवति? अर्थसङ्ग्रहानुसारं अर्थवादे विधिशेषस्य। वायुर्वैः क्षेपिष्टा देवता। अयं मन्त्रांशः अर्थसङ्ग्रहस्य कस्मिन् वेदभागे वर्णितोऽस्ति? अर्थवादस्य। अर्थसङ्ग्रहदिशा क्रमेण सुमेलयतु। विधिमन्त्रः नामधेयः निषेधः अर्थवादः। यागस्य कति रूपाणि सन्ति? द्वे। सामर्थ्यं सर्वशब्दानां लिङ्गम् इत्यभिधीयते। अभिक्रमणादीनां प्रयाजाङ्गकत्वस्य वर्णनं कुत्र भवति? अर्थसङ्ग्रहदिशा अवान्तरप्रकरणे। प्रयोजनवशेन क्रमनिर्णयः स भवति। अर्थसङ्ग्रहदिशा अर्थक्रम। प्रधानक्रमेण योऽङ्गानां क्रमः स भवति। अर्थसङ्ग्रहदिशा मुख्यक्रमः। द्वितीयादिपदार्थानां प्रथमानुष्ठितपदार्थक्रमाद्यः स भवति। अर्थसङ्ग्रहदिशा प्रवृत्तिक्रमः। अहरः सन्ध्यामुपासीत। कस्य विधेः उदाहरणं वर्तते? अधिकारविधेः। समिधो यजति। कस्योदाहरणं भवति? अर्थसङ्ग्रहदिशा ब्राह्मणपाठस्य। प्राशस्त्यनिन्दान्य अन्यतर परं वाक्यं। प्रशास्त्यनिन्दान्य अन्यतर परं वाक्यम् अर्थवादः। पक्षे अप्राप्तस्य प्रापको विधिः कथ्यते। अर्थसङ्ग्रहानुसारं नियमविधिः। मीमांसादर्शने विनियोगः विधौ निरपेक्षो रवः कथ्यते। श्रुतिः। मीमांसादर्शने शब्दसामर्थ्यं कथ्यते। लिङ्गं कथ्यते। अर्थसङ्ग्रहे यत्र न सर्वाङ्गोपदेशः सा कथ्यते विकृतिः। मीमांसादर्शने किं नाम उभयाकाङ्क्षा प्रकरणं
मीमांसा दर्शने किम नाम देशसामान्यम स्थानं समाख्या कतिविधा अर्था संग्रहानुसारं द्विविधा अथातो धर्मजिज्ञासा इत्यत्र जिज्ञासापदे लक्षणा अस्ति विचारे लक्षणा आर्थी भावनायां साधनकांक्षायां कहा करणत्वेन कन्वेति यागादिः। इस प्रकार से सब क्वेश्चन प्रश्नोत्तर आप लोगों के समक्ष प्रस्तुत किया। आशा करता हूं कि आप लोगों को बहुत अच्छा लगा होगा और परीक्षा में 2-4 क्वेश्चन तो ज़रूर इसमें से आएंगे ही आएंगे, ऐसी संभावना प्रकट की जा सकती है।